चक्री चक्रार पंक्तिम हरिरपि च हरीन् धूर्जटिर्धूर्ध्वजान्तानक्षं नक्षत्रनाथोरुणमपि वरुणः कुबराग्रं कुबेरः रम्हसङ्घसुराणां जगदुपकृतये नित्ययुक्तस्य यस्य स्तौतिप्रीतिप्रसन्नोऽन्वहमहिमरुचे सोऽवतात्स्यन्दनो वहाम् नेत्राहीनेन मूले विहितपरिकरः सिद्धसाध्यैर्मरुद्भिः पादोपान्ते स्तुतोऽलं बलिहरिरभसाकर्षणाबद्धवेगः भ्राम्यन्व्योमाम्बुराशावशिशिरकिरणस्यन्दनः सन्ततं वो दिश्याल्लक्ष्मीमपारामतुलितमहिमेवापरो मन्दराद्रिः यज्यायो बीजमह्नामपहततिमिरं चक्षुषामञ्जनं यद्वारं यन्मुक्तिभाजां यदखिलभुवनज्योतिषामेकमोकः यद्वृष्ट्यम्भो निधानं धरणिरससुधापानपात्रं महद्यद् दिश्यादीशस्य भासां तदविकलमलं मङ्गलं मण्डलं वः वेलावर्धिष्णुसिन्धोः पय इव खमिवार्धोद्गताग्र्यग्रहोडु स्तोकोद्भिन्नस्वचिह्नप्रसवमिव मधोरास्यमस्यन्मनांसि प्रातः पूष्णोशुभानि प्रशमयतु शिरःशेखरीभूतमद्रेः पौरस्त्यस्योद्गभस्तिप्स्तिमिततमतमः खण्डनं मण्डलं वः प्रत्युप्तस्तप्तहेमोज्ज्वलरुचिरचलः पद्मरागेण येन ज्यायः किञ्जल्कपुञ्जो यदलिकुलशितेरम्बरेन्दीवरस्य कालव्यालस्य चिह्नम् महिततममहो मूर्ध्निरत्नम् महद्यद् दीप्तांशोः प्रातरव्यात्तदविकलजगन्मण्डनम् मण्डलम् वः कस्त्रातारकाणाम् पतति तनुरवश्याय बिन्दुर्यथेन्दुर्विद्राणादृक्स्मरारेरुरसि मुररिपोः कौस्तुभो नोद्गभस्तिः वह्नेः सापह्नवेव द्युतिरुदयगते यत्र तन्मण्डलम् वो मार्तण्डीयं पुनीता दिवि भुवि च तमांसीव मृष्णन्महांसि यत्प्राच्यां प्राक्चकास्ति प्रभवति च यतः प्राच्यसावुज्जिहानादिद्धं मध्ये यदह्नो भवति ततरुचात् येन चोत्पाद्यते हः पर्यायेण लोकानवति च जगतां जीवितं यच्च तद्वो विश्वानुग्राहि विश्वं सृजदपि च रवेर्मण्डलं मुक्तयेस्तु शुष्यन्त्यूढानुकारामकरवसतयो मारवीणां स्थलीनां येनोत्तप्ता स्फुटन्तस्तडिति तिलतुलां यान्त्यगेन्द्रायुगान्ते तच्चण्डांशोरकाण्डत्रिभुवनदहनाशङ्कया धामकृच्छ्रात् संहृत्यालोकमात्रं प्रलघुविदधतस्तान्मुदे मण्डलं वहाम् उद्यद्युद्यानवाप्यां बहुलतमतमः पङ्कपूरं विदार्य प्रोद्भिन्नं पत्रपार्श्वेष्वविरलमरुणच्छायया विस्फुरन्त्यां कल्याणानि क्रियाद्वः कमलमिव महन्मण्डलं चण्डभानोरन्वीतं तृप्तिहेतोरसकृदलिकुलाकारिणा राहुणाय चक्षुर्दक्षद्विषो यन्न तु दहति पुरः पूरयत्येव कामं नास्तं जुष्टं मरुद्भिर्यदिह नियमिनां यानपात्रं भवाब्धौ यद्वीतश्रान्तिशश्वद्भ्रमदपि जगतां भ्रान्तिमभ्रान्तिहन्ति ब्रध्नस्याव्याद्विरुद्ध
सक्रियमथ च हिताधायि तन्मण्डलं वहा।